त्रिंशत्सर्गः खरसंहारः। भित्वा तु तां गदां बाणैः राघवो धर्मवत्सलः स्मयमानः करं वाक्यं संरब्धमिदमब्रवीत्। एतत्ते बलसर्वस्वं दर्शितं राक्षसाधमा, शक्तिहीनतरो मत्तो वृथा त्वमवगर्जसि। एषा बाणा विनिर्भिन्ना गदा भूमितरङ्गता, अभिधानप्रगल्भस्य तव प्रत्यरिघातिनि। यत्त्वयोक्तं विनष्टानामहमश्रुप्रमार्जनं, राक्षसानां करोमीति मिथ्या तदपि ते वचः। नीचस्य क्षुद्रशीलस्य मिथ्यावृत्तस्य रक्षसः, प्राणानपहरिष्यामि गरुत्मानमृतं यथा। अद्य ते छिन्नकण्ठस्य पेन बुधबुधभूषितं, विदारितस्य मद्बाणैर्महीपासति शोणितं। पांसरूषितसर्वाङ्गः त्रस्तन्यस्तभुजद्वयः, स्वस्य सेकां समालिङ्ग्य दुर्लभां प्रमदामिव। प्रवृद्धनिद्रे शयिते त्वयि राक्षसपांसने, भविष्यन्त्यशरण्यानां शरण्या दण्डका इमे। जनस्थाने हतस्थाने तव राक्षसमच्छरैः, निर्भया विचरिष्यन्ति सर्वतो मुनयो वने। अद्य विप्रसरिष्यन्ति राक्षस्यो हतबान्धवाः, भाष्पार्द्रवदनादीना भयादन्यभयावहाः। अद्य शोकरसज्ञास्ता भविष्यन्ति निरर्थिकाः, अनुरूपकुलाः पत्न्यो यासां त्वं पतिरीदृशः। नृशंसनीच क्षुद्रात्मन्ननित्यं ब्राह्मणकण्टका, यत्कृते शङ्कितैरग्नौ मुनिभिः पात्यते हविः। तमेवम् अभिसंरब्धं ब्रुवाणं राघवं रणे, खरो निर्भर्त्सयामास रोषात्खरतरस्वनः। दृढं खल्ववलिप्तोऽसि भयेष्वपि च निर्भयः, वाच्यावाच्यं ततो हि त्वं मृत्युवश्यो न बुध्यसे। कालपाशपरिक्षिप्ता भवन्ति पुरुषा हि ये, कार्यकार्यं न जानन्ति ते निरस्तषडिन्द्रियाः। एवमुक्त्वा ततो रामं संरुध्य भ्रुकुटीं ततः, स ददर्श महासालमविदूरे निशाचरः। रणे प्रहरणस्यार्थे सर्वतो ह्यवलोकयन्, स तमुत्पाटयामास सन्दश्य दशनच्छदम्। तं समुत्पाट्य बाहुभ्यां विनद्य च महाबलः, राममुद्दिश्य चिक्षेप हतस्त्वमिति चाब्रवीत्। तमापतन्तं बाणौघैश्छित्त्वा रामः प्रतापवान्, रोषमाहारयत्तीव्रं निहन्तुं समरे खरम्। जातस्वेदस्ततो रामो रोषाद्रक्तान्तलोचनः, निर्बिभेदसहस्रेण बाणानां समरे खरम्। तस्य बाणान्तराद्रक्तं बहु शुस्राव फेनिलं, गिरेः प्रस्रवणस्येव तोयधारा परिस्रवः। विह्वलः सकृतो बाणैः खरो रामेण संयुगे, मत्तो रुधिरगन्धेन तमेवाभ्यद्रवद्रुतं। तमापतन्तं संरब्धं कृतास्त्रो रुधिराप्लुतम्, अपासर्पद्वित्रपदं किञ्चित्त्वरितविक्रमः। ततः पावकसङ्काशं वधाय समरे शरं, खरस्य रामो जग्राह ब्रह्मदण्डमिवापरम्। सतं दत्तं मखवता सुरराजेन धीमता, सन्दधे चापि धर्मात्मा मुमोच च खरं प्रति। स विमुक्तो महाबाणो निर्घातसमनिस्वनः, रामेण धनुरायम्य खरस्योरसि चापतत्। स पपात खरो भूमौ दह्यमानः शराग्निना, रुद्रेणेव विनिर्दग्धः श्वेतारण्ये यथान्तकः। सवृत्र इव वज्रेण फेनेन नमुचिर्यथा, बलो वेन्द्राशनिहतो निपपात हतः करः। ततो राजर्षयः सर्वे सङ्गताः परमर्षयः, सभाज्यमुदिता रामम् इदं वचनमब्रुवन्। एतदर्थं महाभागा महेन्द्रः पाकशासनः, शरभङ्गाश्रमं पुण्यमाजगाम पुरन्दरः। आनीतस्त्वमिमं देशमुपायेन महर्षिभिः, येषां वदार्थं क्रूराणां रक्षसां पापकर्मणां। तदिदन्नः कृतं कार्यं त्वया दशरथात्मजा, सुखं धर्मं चरिष्यन्ति दण्डकेषु महर्षयः। एतस्मिन्नन्तरे देवाश्चारणैः सह सङ्गताः, तुन्दुभिश्चाभिनिघ्नन्तः पुष्पवर्षं समन्ततः। रामस्योपरि संहृष्टा वावृशुर्विस्मितास्तदा,
अर्धाधिकमुहूर्तेन रामेण निशितैः शरैः 14 रक्षसां भीमकर्मणा करदूषणमुख्यानां निहतानि महाहवे अहो बत महत्कर्म रामस्य विदितात्मनः अहो वीर्यमहोदाक्षं विष्णोरिव हि दृश्यते इत्येवमुक्त्वा ते सर्वे ययुर्देवा यथागतम् एतस्मिन्नन्तरे वीरो लक्ष्मणः सह सीतया गिरिर्दुर्गाद्विनिष्क्रम्य संविवेशाश्रमं सखी ततो रामस्तु विजयी पूज्यमानो महर्षिभिः प्रविवेशाश्रमं वीरो लक्ष्मणेनाभिपूजितः तन्दृष्ट्वा शत्रुहन्तारं महर्षीणां सुखावहं बभूवरुट्टा वैदेही भर्तारं परिषस्वजे मुदा परमया युक्ता दृष्ट्वा रक्षो गणान् हतान् रामं चैवाव्ययं दृष्ट्वा तुतोष जनकात्मजा ततस्तुतं राक्षससङ्घमर्दनं सभाज्यमानं मुदितैर्महर्षिभिः पुनः परिष्वज्य शशिप्रभानना बभूवरुष्टा जनकात्मजा तदा इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रकायां संहितायामरण्यकाण्डे खरसंहारो नाम 30 सर्गः जानकीकान्तस्मरणं जय जय राम राम।